सर्वाशुनाशकं नमामि तं विनायकम् न ते तदातिभीकरं नवोदितार्थभास्वरं न मत्सुरादिनिर्जरं न ताधिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् शङ्करं निरस्तदैत्यकुञ्जरं गदेतरोदरं वरं वरे भवक्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनातिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततम् पञ्चरत्नमादरेण योन्महं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगितामयोषतां सुसाधिते सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरा जय गणेश जय